श्री हनुमते नमः। श्री परमात्मने नमः। अथ श्री ऋणमोचन अंगारक स्तोत्रम्। स्कंद उवाच। ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत्। ब्रह्मोवाच। वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। अस्य श्री अंगारक महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। अंगारको देवता मम ऋणविमोचनार्थे अंगारक मंत्रपाठे विनियोगः। रक्तमाल्याम्बरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायो सर्वकामफलप्रदः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः। अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा। एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः। ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन्। एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत्। महतिं श्रियमाप्नोति धनदेन समो भवेत्। भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते। अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशो विनाशय। भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः। ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते। रक्तमाल्याम्बरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायो सर्वकामफलप्रदः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः। अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा। एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः। ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन्। एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत्।
महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते रक्तमाल्याम्बरधरः शूलशक्ते गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत् महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते रक्तमाल्याम्बरधरः शूलशक्ते गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत् महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अंगारकमहीपुत्र भगवन् भक्तवत्सल
नमस्तेऽस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते रक्तमाल्याम्बरधरः शूलशक्ते गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत् महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेऽस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते रक्तमाल्याम्बरधरः शूलशक्ते गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत् महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेऽस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि
गृहाणार्घ्यं नमोऽस्तु ते। रक्तमाल्याम्बरधरः शूलशक्ते गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत् महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते रक्तमाल्याम्बरधरः शूलशक्ते गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखे भवेत् महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते रक्तमाल्याम्बरधरः शूलशक्ते गदाधरः चतुर्भुजो मेषगतो वरदश्च धराशुतः
मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशो विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा 21 नामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदग्रतः ताश्च प्रमार्जये नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखे भवेत् महतिं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दते अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेऽस्तु महाभाग ऋणमाशो विनाशय भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते।